धारिणी गोसांबा सरकी देवी नारायणी नमोस्तुते स्वाहा। त्रिशूल चंद्राहिनरे महावृषभवाहिनी माहेश्वरी रूपेण नारायणी नमोस्तुते स्वाहा। मयूर कुंकुमृते महासती धरेनगे कुमारूपसंस्थाने नारायणी नमोस्तुते स्वाहा। शङ्खचक्रासारङ्गगैर्वर्मायुधे प्रसीद विष्णवी रूपे नारायणी नमोस्तुते स्वाहा। गेवोग्रमाजग्रे नसुन्दरे वरारूपिणी नारायणी नमोस्तुते स्वाहा। नैशिंगरूपिणुग्ने नादुन्दर्मूर्तमे त्रैलोक्यदासहिते नारायणी नमोस्तुते स्वाहा। किरीटीन महावज्रे सहस्रयोजने भानळे नारायण नमोस्तुते स्वाहा। शिवदूतेश्वरूपेण हरदत्त महाबले रूपे महारावे नारायण नमोस्तुते स्वाहा। नष्टाग्रालवने शिरुमाला विभूषणे चामुण्डे पुण्यवदने नारायणे नमोस्तुते स्वाहा। लक्ष्मी लक्ष्मी महाविद्ये सत्य महाराते महाविद्ये नारायणे नमोस्तुते। निधे वरस्वते सरस्वती वरे भूतिवा प्रविदांसे निधे तुमसे देशे नारायणे नमोस्तुते स्वाहा। सर्वस्वरूपे सर्वेशे सर्वसत्ये सर्वनिधे हे हस्त्रायणो देवी दुर्गे देवी नमोस्तुते स्वाहा। एतं देवनं सम्मलोचनं देवस्तां पादुना सम्पादिकवेदिव्यकादयने नमोस्तुते स्वाहा। ज्वालाकालपत्यवंशकासुनं देशुनं पादुनो भेदवदयानि नमोस्तुते स्वाहा। रुष्टादुगमासकलानभीष्टान् त्वामासिदानां त्वामासिदाया सदां प्रयान्ति स्वाहा। एतत्कृतं यत्कलनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेकैरोधात्ममूर्तिं कृत्वाम्बिकेरात्मकरोति कन्या स्वाहा। विद्यासु शास्त्री विवेकदीपे खादे खुवाके भुजगात्वधन्या मम त्वगर्ति महान्धकारे विभ्रामयन्ते तदते विश्वं स्वाहा। रक्षांसि गयत्रु गविघास्य नागा दयत्रारयोदय शिवराय यत्र दावानरो यत्र मध्ये तत्र स्थितात्वं परिवास विश्वं स्वाहा। विश्वेश्वरी त्वं परिवास विश्वं विश्वात्मिकाधारयसेति विश्वं विश्वेशवन्द्या भवते भवन्ते।